स्वागतान् वितरामि। अत्र समवेतान् सर्वान् ज्ञानार्थिनः, अध्यापकान्, संशोधन विद्यार्थिनः सर्वांश्चाहं हार्दान् स्वागतवचांसि वितरामि। अद्य वयं दशदिनात्मके कार्यक्रमे उपस्थिताः। दशदिनात्मक कार्यक्रम संकुले वयं चतुर्थे दिवसे वयं स्मः। अस्य कार्यक्रमस्य आयोजनम् अस्माकं कुलपति महोदयस्य प्रोफेसर के.ई. देवनाथन महोदयस्य आदेशानुसारम् उपक्रामति। तत्र मान्याः कुलसचिवाः प्रोफेसर कोट्टेश्यं महाभागाः अपि उपस्थिताः। तांश्च अहं सप्रश्रयं स्वागतं कृत्वा अद्यतन कार्यक्रमे भाषणकारद्वयम् अत्र उपस्थापयिष्यामि। तत्र प्रथमाः वर्तन्ते डॉक्टर एच.के. सुरेशाचार्य महाशयाः। एते उडुपिस्थ प्रसिद्ध एस्.एम्.एस्.पी. महाविद्यालये बहूनि संवत्सराणि यावत् प्राचार्य पदवीम् अलंकृत्य बहून् शिष्यान् निर्माय प्राप्त धन्यताः वर्तन्ते। एते अधुना निवृत्ताः, अध्यापन कार्यतः न तु निवृत्ताः, ते प्रवृत्ताः एव। तान् अहं सप्रश्रयं स्ववाग् व्यवहारेण अस्मान् प्रबोधयन्तु इति प्रार्थये। एते अलङ्कारशास्त्रे कृतबहुपरिश्रमाः, ग्रथित बहुग्रन्थाः। एते अद्य अस्मान् उद्दिश्य टीचिंग ऑफ अलङ्कारशास्त्रस्य अध्यापनम् इत्येतं विषयम् अधिकृत्य स्वविषयम् उपस्थापयन्तु इति अहं प्रार्थये। आचार्यवर्यः। हरये नमः। हरि ओम। श्रूयते किल? श्रूयते महाभाग, श्रूयते। श्री गुरुभ्यो नमः। हरि ओम। स्मृतापि तरुणातपं करुणया हरन्तीं नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। व्यासाय भवनाशाय श्रीशाय गुणराशये हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। हरये नमः। कार्यागारस्य आरम्भे कार्यागारस्य प्रधान संचालकाः सन्ति कुलपति महोदयाः। तेषां सन्निधौ प्रणति संततिं समर्पयामि। अस्मिन् कर्मणि व्यापृताः सन्ति बहवः विश्वविद्यालयस्य अधिकारिणः। तानपि प्रणिपत्य अध्यापक प्राध्यापकाः कार्यक्रमे अस्मिन् इदानीम् उपस्थिताः सन्ति। तेभ्यः सर्वेभ्यः सादरं प्रणामान् वितरामि। कंठे कश्चन क्लेशः वर्तते अद्य यद्यपि, अथापि किञ्चिदिव वक्तुम् उत्सुकते मे मनः। यद्यपि अलङ्कारशास्त्रस्य पाठनक्रमः कथमस्ति, अस्य विषये अस्माभिः तदभिवृद्धिविषये अस्माभिः किं करणीयं भवति। एवं पूर्वमेव सूचना दत्ता अस्ति। अलङ्कारशास्त्रस्य अभिवृद्धौ अस्माभिः के कार्यक्रमाः आयोजनीयाः इत्यपि वक्तव्यम् इति सूचना प्राप्ता अस्ति। इदानीम् अलङ्कारशास्त्रसम्बद्धाः वयं सर्वे
यद्यपि कर्नाटक संस्कृत महाविद्यालयस्य बहवः महाविद्यालयाः तत्सम्बन्धिनः इदानीं यद्यपि विराजन्ते, अयं प्रमुखो अयं विषयः सर्वेष्वपि महाविद्यालयेषु अवश्यम् अलङ्कारशास्त्र विभागः भवत्येव। सर्वत्रापि तर्कशास्त्र विभागः भवति वा न वा, अथवा वेदांत विभागः, तत्रापि कश्चन वेदांत विभागः भवति, अन्य विभागः न भवति। इयम् अवस्था अस्मासु दृश्यते। परन्तु सर्वेष्वपि महाविद्यालयेषु अलङ्कारशास्त्र विभागः वर्तत एव, कुत्रापि नास्ति इति न। अतः अलङ्कारशास्त्र विभागे अध्ययनं कुर्वाणाः छात्राः अपि बहवः अस्माकम् उपलभ्यन्ते। परन्तु तत्तद्देशमनुसृत्य विद्यार्थिषु किञ्चित् सर्वत्रापि वैविध्यं भवत्येव। परन्तु अलङ्कारशास्त्र अध्ययनशालिनः विद्यार्थिनः बहवः इत्यत्र नास्ति संशयः। अलङ्कारशास्त्र अध्यापकानाम् अस्माकं मनसि तु कदाचित् इयं भावना भवेत्, अलङ्कारशास्त्रस्य अस्य किं शास्त्रत्वम् अस्ति वा न वा इति। आरम्भे अस्माभिः आलोचनीयम्। इयम् आशंका यदि जागर्त्य अस्माकं मनसि, तर्हि अवश्यम् उत्सादनीया इयं शंका। यतः सर्वेषां शास्त्राणां यथा शास्त्रत्वं वर्तते, तथैव अस्यापि शास्त्रस्य शास्त्रत्वं, सुविशिष्टं शास्त्रत्वं सिद्धमस्ति, वर्तत एव। प्रायः वेदान्तशास्त्रस्य प्राधान्यं शास्त्रप्रपञ्चे दृश्यते। तर्कशास्त्र विभागे ये परिश्रमं कृतवन्तः, अथवा व्याकरणशास्त्र विभागे ये परिश्रमं विहितवन्तः, तैरपि वारं वारम् एतद् वाक्यम् उच्यते, काणादं पाणिनीयञ्च सर्वशास्त्रोपकारकम् इति। यद्यपि प्रधानतया कणादशास्त्रस्य पाणिनीय व्याकरणशास्त्रस्य च शास्त्रत्वं वर्तत एव, तत्र नास्ति संशयः। अथापि अन्यशास्त्रोपकारकत्वं वर्तते अस्माकं शास्त्रस्य इति सर्वे वदन्ति। तदेकत्र तिष्ठतु। एवं तेषां शास्त्राणां यदि शास्त्रत्वं वर्तते, तद्वदेव अलङ्कारशास्त्रस्यापि शास्त्रत्वम् उररीकृतमस्ति। यतः शास्त्रं नाम किं? शासनात् प्रशंसनाच्च शास्त्रम् इत्युच्यते। एवञ्च विशेषरूपेण कश्चित् पदार्थाः निवेदितव्याः भवन्ति। ज्ञानभागस्य अभिवृद्धिं स्वीकृत्य तत्र ज्ञानविभागस्य प्रसरणाय अभिवृद्धि दिशि च विशेषरूपेण यत्किञ्चित् देयं भवति। एवञ्च अलङ्कारशास्त्रे किमस्ति? नेदम् अलङ्कारशास्त्रम् अतीव नवीनं नूतनम् अत्यंत प्राचीनमस्ति इदम् अलङ्कारशास्त्रम्। अलङ्कारशास्त्रस्य प्रवर्तको भवति भरतमुनिः इति अस्माभिरुच्यते।
एवञ्च भरतमुनिः कदा आसीत् 2000 वर्षेभ्यः प्रागेव भरतमुनिरासीत् अतः तत्कालात् आरब्धमस्ति इदं शास्त्रम् अतः प्राचीनतमत्वं शास्त्रस्य अस्य वर्तत एव तदानीम् एव अयं भरतमुनिः नाट्यशास्त्रं रचितवान् नाट्यशास्त्रे अलङ्कारसम्बद्धाः सर्वे विषयाः सुष्ठु तदानीमेव निरूपिताः सन्ति इदानीं द्वैतशास्त्रमस्ति अद्वैतशास्त्रं वर्तते विशिष्टाद्वैतशास्त्रम् इत्यपि वर्तते एतानि शास्त्राणि कदा समुत्पन्नानि सप्ततमशतमानात् अनन्तरम् एतेषां शास्त्राणाम् उदयः एतेषां शास्त्राणाम् आविर्भावः यदा शङ्कराचार्याः समागताः तदारभ्य अद्वैतशास्त्रम् अनन्तरं रामानुजाचार्याणां कालात् तैरेव तस्य विशिष्टाद्वैतमतस्य प्रतिष्ठापकाः सन्ति तदानीं विशिष्टाद्वैतशास्त्रं समागतम् अनन्तरं मध्वाचार्याणां समागमनानन्तरं विशेषरूपेण द्वैतशास्त्रम् इति समागतमस्ति एवं शक्तिविशिष्टाद्वैतं वा अथवा शिवाद्वैतं वा अन्यान्यदर्शनानाम् आविष्कारः अलङ्कारशास्त्रस्य आविष्कार अनन्तरमेव सञ्जातम् इति विशेषरूपेण अस्माभिरालोचनीयम् अतः दण्डी कदा आसीत् सप्तमशतमानात् पूर्वमेव दण्डी आसीत् दण्डी महाकवेः काव्यादर्शः इदानीमपि प्रतिभाति सर्वत्र समुल्लसति तत्रैव अलङ्कारशास्त्रसम्बद्धाः विचाराः बहवः तदानीमेव प्रकटिताः सन्ति सोऽपि पुरुषः कदा आसीत् कविः सप्ततमशतमानात् पूर्वमेव दण्डी कविः आसीत् अतः मया उच्यते अलङ्कारशास्त्रस्य शास्त्रत्वं न इदानीम् अस्माभिरुच्यते पूर्वमेव अत्यन्त प्राक्तनकाले एव इदं शास्त्रम् इति सर्वैः गृहीतमस्ति अपि च शास्त्रस्य अस्य काचित् परम्परा इति विद्वत्परम्परा इत्यपि वर्तते भामः आगतः अनन्तरं वामनः आगतः एवं क्रमेण इदानीं जगन्नाथः वर्तते विश्वनाथः जगन्नाथः आसीत् विश्वनाथः आसीत् एवमेव क्रमेण एतावत् पर्यन्तमपि अलङ्कारशास्त्रस्य अभिवृद्धिः दृश्यते एव अतः शास्त्रस्य कालदृष्ट्या कविदृष्ट्या शास्त्रकाराणां दृष्ट्या यदि वयम् आलोचनं कुर्मः तर्हि अतीव प्राक्तनत्वं वर्तते प्राचीनतमम् इदं शास्त्रम् अतः शास्त्रत्वम् उररीकरणीयम् अपि च बहवः ग्रन्थाः लिखिताः सन्ति एतावदवधि अलङ्कारशास्त्रे सहस्राधिक शास्त्रीयग्रन्थाः शोभन्ते अतितराम् अतः शास्त्रमिदं सुदृढम् अस्ति बहवः विचाराः अत्र निर्दिष्टाः सन्ति बहवः विषयाः अत्र चर्चिताः सन्ति नूतनाः विषयाः अन्येषां शास्त्राणां कृते नूतनाः विषयाः अस्मादेव शास्त्रात् बहिरागताः सन्ति प्रदत्ताः सन्ति अतः अलङ्कारशास्त्रस्य शास्त्रत्वं वर्तते एव अतः तत् स्थिरीकृत्य अस्माकं मनसि उत्तरत्र वयं प्रवृत्तिं कुर्मः अपि च इदमेव शास्त्रम् इत्युच्यते अन्यैः किं तत् शास्त्रं यत्र मोक्षः प्रतिपाद्यते यस्य शास्त्रस्य अध्ययनेन अस्माकं मोक्षमार्गः उद्घाटितो भवति तदेव शास्त्रम् इत्यपि उच्यते तदपि अत्र विलसति
सुकुमारमतीनां राजकुमाराणां कृते सरलया पद्धत्या नवीनशैल्या सुलभमार्गेण आध्यात्मिकविचाराः अत्र निरूपिताः सन्ति। काव्येषु बहुधा वर्णनम् अस्माकं दृश्यते। काव्यान्येव मूलतः अस्माकम् अलङ्कारशास्त्रस्य आधारभूतानि काव्यानि एव। नाटकग्रन्थाः कृतयः बहवः सन्ति इदानीम्। एवञ्च नूतनाः विषयाः यस्मात् शास्त्रात् बहिरागच्छन्ति तस्य ग्रन्थस्य शास्त्रत्वम् अंगीक्रियते सर्वैः। अतः नूतनाः विषयाः दत्ताः सन्ति अलङ्कारशास्त्रादपि। अतः शास्त्रत्वम् अस्माभिः अवश्यम् अंगीकरणीयमेव। धर्मार्थकाममोक्षाणां वैचक्षण्यं कलासु च करोति कीर्तिं प्रीतिं च साधुकाव्यनिषेवणम् इत्युक्तं काव्यं यशसे अर्थकृते शिवेतरक्षतये सद्यः परनिर्वृतये कान्ता संमिततया उपदेशयुजे इत्यादिकमपि बहुधा लिखितमस्ति। एवञ्च अस्य शास्त्रस्य प्रयोजनं किं? काव्यस्य यत् प्रयोजनम् इत्युच्यते तदेव अस्य शास्त्रस्यापि प्रयोजनं भवति। अतः विशिष्टं प्रयोजनम् अलङ्कारशास्त्रस्यापि वर्तते। अतः शासनमपि क्रियते। अतः इदं शास्त्रम्। अतः एतत् शास्त्रं विस्ताररूपेण वक्तव्यं भवति। सर्वत्र शास्त्रस्य अस्य प्रसारः भवेत्। मया पूर्वमेव कथितम्, अस्मिन् कर्नाटकराज्ये विशेषरूपेण अलङ्कारशास्त्रस्य अध्येतारः विद्यार्थिनः बहवः सन्ति। इतरशास्त्रेभ्यः यदि विचारः क्रियते तर्हि अलङ्कारशास्त्रस्य अध्येतारः विद्यार्थिनः संख्यादृष्ट्या बाहुल्यम् उपगच्छन्ति। अतः अलङ्कारशास्त्रीयग्रन्थाः विशेषरूपेण तत्कृते बोधनीयाः भवन्ति। पाठक्रमविषये अहम् एतावत् ब्रवीमि। सर्वेषु महाविद्यालयेषु एकरूपेण पाठः नैव कर्तुं शक्यते। पाठ्यक्रमः इति कश्चन क्रमः वर्तते। सतु क्रमः प्रदेशं स्वीकृत्य किञ्चिदिव भिद्यते। सर्वत्र एकरूपेण वक्तुं न शक्यते। ग्रामीणभागेपि ग्रामीणप्रदेशेपि संस्कृतमहाविद्यालयः वर्तते। तत्र विद्यार्थिनः समागच्छन्ति, अलङ्कारशास्त्रविभागे उल्लसन्ति, परन्तु तेषां पाठनक्रमः अन्यः भवति। क्वचित् नगरप्रदेशेषु इदानीं विश्वविद्यालयेषु विद्यार्थिनः समागताः सन्ति, अलङ्कारशास्त्रविभागं प्रति प्रविष्टाः सन्ति। अन्यशास्त्रम् अधीत्य केचन शास्त्रमेतत् प्रविशन्ति, अथवा BA इत्यादिकं समाप्य अनन्तरं शास्त्रम् एतत् शास्त्रं प्रविशन्ति। ते विद्यार्थिनः किञ्चिदिव प्रबुद्धाः भवन्ति। अतः तान् उद्दिश्य यदि पाठं कुर्मः तर्हि पाठ्यक्रमः अन्यः भवति। पाठनक्रमः तत्र विशिष्टः भवति, विलक्षणः भवति। अतः विद्यार्थिनां बुद्धिक्रमं परिशील्य आरम्भे तावत् सूक्ष्मरूपेण अस्माभिः पाठनं करणीयं भवति।
पाठनविषयेपि प्रथमतः शास्त्रस्य यन्महत्त्वम् इति सम्यक् तेषां मनसि भवेत् तथा शास्त्रस्य महत्त्वम् अस्माभिः प्रतिपादनीयं भवति। शास्त्रस्य महत्त्वस्य प्रतिपादनानन्तरं शास्त्रे विद्यार्थिनाम् अभिरुचिः समीचीनतया भवेत्। तदानीं तेषु आसक्तिः वर्धते अध्ययनार्थम्। अनन्तरं यत्किमपि वयं बोधितुं समर्थाः भवेम। अतः विद्यार्थिषु अभिरुचिः भवेत्। अपि च अन्येभ्यः शास्त्रेभ्यः अस्य शास्त्रस्य पाठनक्रमः किञ्चित् विलक्षणः भवत्येव। यतः इदानीं पश्यतु, तर्कशास्त्रस्य पाठः भवति। तत्र कथं भवति? वाक्यानां प्रथमतः समीचीनतया पठनं भवति। अनन्तरं योऽयं विषयः प्रतिपाद्यते निरूप्यते तत्र विद्यार्थिनः उद्दिश्य अस्माभिः बोध्यते, स तु विषयः मनसा तैः अवधारणीयः। अनन्तरं प्रति वाक्यं स्वीकृत्य तत्र शब्दान् स्वीकृत्य विशिष्य तत्र समन्वयकरणं कथम् इति विचार्यते तर्कशास्त्रज्ञैः तर्कपाठनविषये। एवं व्याकरणशास्त्रस्य पाठनक्रमः अन्यः भवति। परन्तु अस्माकम् अलङ्कारशास्त्रस्य पाठने इयं विशिष्टता प्रतिभाति मम। अत्र कण्ठस्थीकरणम् अस्माकम् अत्यन्तम् आवश्यकम्। अतः प्रतिदिनम् अस्माभिः किं कर्तव्यं? कण्ठस्थीकरणे अस्माभिः अवधानं देयं भवति। इदानीं कुवलयानन्दः वर्तते अथवा रसगङ्गाधरो वा भवतु, ध्वन्यालोको वा भवतु, तत् पाठनप्रसङ्गे अस्माभिः प्रतिदिनं यद्यत् पाठ्यते, अनन्तरं भाविदिने पाठात् पूर्वं यद्यत् एतावदवधि पाठितं वर्तते तस्य पुनः कण्ठस्थीकरणम् आवश्यकं भवति। वारं वारं ते श्लोकाः कथनीयाः। अध्यापकोऽपि उच्चस्वरेण वदति, विद्यार्थिनः तमनुसृत्य पुनः तेषां वाक्यानां पुनः पुनः पठनं कुर्वन्ति। यतः परीक्षायां पुनः उदाहरणानाम् उल्लेखः अत्र कर्तव्यं भवति। तर्कशास्त्रस्य पाठविषये अयं क्रमः नास्ति। तत्र विषयः मनसि अवगतो भवेत्। तद्विषयं संस्मृत्य किं कुर्वन्ति? तदालोच्य स्वकीयं वाक्यं तत्र उपयुज्य तमेव विषयं पूर्णरूपेण ते लिखन्ति। तत्र भाषायाः प्राधान्यं न भवति, विषयस्य प्राधान्यं भवति। किञ्चिदिव लक्षणम् उच्यते, अस्य लक्षणस्य कुत्र अतिव्याप्तिः भवति? अतिव्याप्तेः परिहारार्थं किं विशेषणम् अत्र देयम्? यदि विशेषणं यदि दीयते तर्हि लक्षणं किं परिष्कृतं भवति? एवञ्च एतादृशलक्षणस्य अनुसरणेन सा अव्याप्तिः अथवा अतिव्याप्तिः कथं परिहृता भवति इति यदि मनसि एतत् सर्वं यदि ज्ञायते, बुद्धो भवति, अवबुद्धो भवति, यदि ज्ञातो भवति तर्हि एव सुलभतया अतिवेगेन तत्सर्वं लेखितुं शक्यते। तर्कशास्त्रविषये तत्र श्लोकानां कण्ठपाठः, कण्ठपाठस्य तत्र आवश्यकता न भवति। विशेषरूपेण तस्य अन्ततः गत्वा विषयस्य अवगमनमेव तत्र प्राधान्यम् अवगच्छति। एवमेव वेदान्तशास्त्रविषयेपि एवमेव भवति। तत्रापि श्लोकाः न भवन्ति भोः, तत्र वाक्यानां कण्ठस्थीकरणम् इति न भवति। विशेषरूपेण विषयाणां मनसि दृढतया विषयाणां मनसि स्थापनं भवेत्। यदि स्थाप्यते तर्हि
विषयाणां ज्ञानेन प्रश्नस्य झटिति उत्तरं लेखितुं शक्यते स्वीयवाक्यैः एव। परन्तु अलङ्कारशास्त्रे तथा नास्ति। अलङ्कारशास्त्रे लक्षणं किम्? इदानीम् उपमालक्षणं किम्? लक्षणम् अस्माभिः लेखनीयं भवति। अस्माभिः यदालोचितं वर्तते तदेव लक्षणम् इति विभाव्य तल्लेखितुं नैव शक्यते। उपमा यत्र सादृश्य लक्ष्मीरुल्लसति द्वयोः हंसीव कृष्णते कीर्तिः स्वर्गङ्गाम् अवगाहते इति एतद्वाक्यमेव अस्माभिः तत्र लेखनीयं भवति। परीक्षकैः तदेव अपेक्षते। अतः कण्ठस्थीकरणम् अत्यन्तम् आवश्यकं भवति। अतः अस्माभिः पाठनक्रमः कीदृशः अस्माभिरनुसरणीयः। अतः प्रतिदिनं यदा कक्षायाः आरम्भः भवति तदानीं तस्य ग्रन्थस्य आरम्भतः अस्माभिः उच्चस्वरेण विद्यार्थिभिः साकम् अयम् अध्यापकोऽपि उच्चस्वरेण तद्वाक्यानां वा श्लोकानां वा कथनं करणीयम् तद्वक्तव्यं भवति। प्रतिदिनं तदेव अस्माभिरुच्यते, तदेव पारायणम् इति। प्रतिदिनं श्लोकानां पारायणं भवेत्। अनेन किं भवति? यदा परीक्षायां प्रश्नाः अस्माकं पुरतः उपस्थाप्यन्ते तदानीं तद्दृष्ट्वा झटिति ते श्लोकाः अस्माकं मानसप्रदेशम् आगच्छन्ति। तदानीं तादृशश्लोकानां लेखनम् अत्यन्तम् आवश्यकं भवति। तेन च अङ्काः उपलभ्यन्ते। अवगमनमपि आवश्यकमेव। यदि नावगच्छति विषयं तर्हि समीचीनतया लेखितुं नैव शक्यते। तज्ज्ञातम् अवगतोऽपि विषयः, यदि विषयः अवगतो भवति न भवति इति न, अवगत्यनन्तरमपि यदि श्लोकाः मनसि न स्फुरन्ति तर्हि समीचीनतया उत्तरं तत्र लेखितुं नैव शक्यते। अतः अलङ्कारशास्त्रविषये मदीयः अनुभवः एवं वदति, अवश्यं कण्ठस्थीकरणं करणीयम्। अतः प्रतिदिनं कक्षायाः आरम्भकाले एव इदानीम् उपमा यत्र सादृश्य लक्ष्मीरुल्लसद्वयो हंसीव कृष्णते कीर्तिः स्वर्गङ्गाम् अवगाहते गुणदोषो बुधो गृह्णन् इन्दुक्ष्वेढा विवेश्वरः शिरसा श्लाघते पूर्वं परङ्कण्ठे नियच्छति इति उत्तरत्र एवं क्रमेण पारायणं कुर्वन्नेव विद्यार्थी गच्छेत्। अध्यापकः तस्य साहाय्यं करोत्येव। एवञ्च अध्यापकानां विद्यार्थिनां कृते कण्ठपाठः भवति। अनेन किं भवति? यः कोऽपि झटिति परीक्षकः आगत्य किमधीतं भवता एकं श्लोकं वद, उपमा नाम का, उपमायाः लक्षणं किम्, कः श्लोकः अत्र उदाहरणत्वेन उल्लिखितः वद इति चेत् झटिति श्लोकं वक्तुं शक्यते। यदि श्लोकः कण्ठस्थीकृतो न भवति तर्हि वक्तुमेव न शक्यते। तत्र विषयान् स्वीकृत्य यद्यपि प्रतिपादनं कर्तुं शक्यते, भवतु नाम प्रतिपादनं, तस्य समन्वयं कर्तुं शक्यते, भवतु नाम समन्वयः, परन्तु यदि श्लोकाः न उल्लिख्यन्ते तर्हि परिपूर्णतां न गच्छति। उत्तरम् इति पूर्णरूपेण उत्तरं न भवति। अतः अवश्यम् अस्माभिः पाठनकाले कण्ठस्थीकरणविषये श्रद्धा विधेया, सा सरणिरेव अनुसर्तव्या इति मदीया मतिः। अपि च पाठनकाले विद्यार्थिनः भवन्ति। यद्यपि अस्माकं पाठ्यक्रमः एव एवं वर्तते, अलङ्कारशास्त्रीयविद्यार्थिनां कृतेपि तर्कशास्त्रस्य परिचयः भवेत् इति तत्र तर्कशास्त्रमपि किञ्चिदिव तत्र निक्षिप्तमस्ति। व्याकरणशास्त्रस्य परिचयो भवेत्। अन्यथा किं भवति? अस्माकम् अलङ्कारशास्त्रम् इति यदस्ति तत् केवलम् अलङ्काराणां प्रतिपादनं सरलया वाण्या सरलया भाषया
ते सर्वे विषयाः प्रतिपाद्यन्ते इति न तर्कशास्त्रसम्बद्धाः विषयाः अपि आगच्छन्ति। यतः वयं पश्यामः यदि उत्तरत्र गच्छति तर्हि उत्तमकक्षायां यदा विद्यार्थी अवतरति तदानीं झटिति तस्य पुरतः रसगंगाधरग्रन्थः आगच्छत्येव। आरम्भे एव क्लेशम् अनुभवति सः यदि अन्यशास्त्रज्ञानं न भवति तर्हि अतः अध्यापकोऽपि पाठकोऽपि किञ्चिदिव अन्यशास्त्रस्य विशेषरूपेण परिचयं विद्यार्थिनं प्रति करणीयमेव भवति। यदि न भवति तर्हि सम्यक् स तु विषयः अवगतो न भवति। यतः आरम्भे एव रमणीयार्थप्रतिपादकशब्दः काव्यम् इत्युक्तम्। किं काव्यस्य लक्षणं? प्रथमं वाक्यम् इदमेव वर्तते, रमणीयार्थप्रतिपादकशब्दः काव्यम् इति उक्तम्। निष्कृष्टं लक्षणं किम् इति पुनः तत्रैव उच्यते। चमत्कारजनकभावनाविषयार्थप्रतिपादकशब्दत्वं यत्प्रतिपादितार्थविषयकभावनात्वं चमत्कारजनकतावच्छेदकं तत्त्वं स्वविष्टजनकतावच्छेदकता अर्थप्रतिपादकता संसर्गेण चमत्कार्थत्वं वा काव्यत्वम् इति एवं विशिष्टक्रमेण जगन्नाथः किमुक्तवान्? सर्वत्र यल्लक्षणम् उक्तं तदेव लक्षणं विशिष्टरीत्या अयं प्रतिपादयति जगन्नाथः। तर्कशास्त्रशैल्या इमं विषयं प्रतिपादितवान् अस्ति। एवञ्च तत्र अत एव पूर्णरूपेण सावधानम् आरम्भे अतः पाठको भवति तत्र किं वर्तते, लक्षणं किमस्ति, तस्य विभागः कथं करणीयः इति आरम्भकाले एव सर्वं विविच्य विभजनं कृत्वा सूक्ष्मरूपेण अन्यशास्त्रस्य प्रमेयान् किञ्चिदिव उक्त्वा आरम्भे अनन्तरं तस्य पाठः करणीयो भवति। तस्य कार्यकारणसम्बन्धः उच्यते। चमत्कारजनकभावनाविषयार्थप्रतिपादकशब्दत्वम् इति कथने किमिदं वाक्यम् अलङ्कारशास्त्रात् उपलभ्यते अथवा अन्यस्मिन् शास्त्रे विलसति इत्येव न ज्ञायते। अतः किं करणीयं भवति? तदानीं किञ्चिदिव पाठकः किं करोति? नैव रमणीयार्थप्रतिपादकशब्दः काव्यम्। एवञ्च यत् काव्येन लोकोत्तर आनन्दः अस्माकम् उपलभ्यते तदेव काव्यं भवति इति सामान्यतः अर्थः। परन्तु अत्र या शैली प्रयुक्ता वर्तते सा शैली तु अत्यन्तं विशिष्टा वर्तते। अतः किञ्चिदिव तर्कशास्त्रस्य प्रमेयः अत्र अस्माभिरनुसरणीयः। तदर्थम् आरम्भे एव अस्माभिर्वक्तव्यं भवति। अयं कार्यकारणभावसम्बन्धः उच्यते। भोः, घटं प्रति दण्डः कारणं, घटः किं कार्यं, कार्यता घटनिष्ठा, कारणं किं दण्डः, कारणता दण्डनिष्ठा, दण्डनिष्ठकारणतायाः घटनिष्ठकार्यतायाश्च निरूपितत्वसम्बन्धः वर्तते। एवञ्च घटनिष्ठकार्यता निरूपितदण्डनिष्ठकारणता। दण्डे दण्डत्वरूपो धर्मः वर्तते। अतः घटनिष्ठकार्यता निरूपितदण्डनिष्ठकारणतायां दण्डत्वम् अवच्छेदकम् एतद् वक्तव्यं भवति। यदि एवम् उच्यते तत् कथम् इति पुनः तत्र फलकमध्ये लिखित्वा सावधानं तस्य विवृतिः करणीया, विवरणं देयं भवति। तेन अर्थज्ञानं झटिति जायते तस्य। तदानीं ज्ञायते ओ चमत्कारजनकभावनाविषयार्थप्रतिपादकशब्दत्वम् इत्यस्य अर्थः कः। ओ चमत्कारजनिका भवति भावना, भावना विषयः भवति काव्यार्थः, तादृश अर्थस्य प्रतिपादकः भवति शब्दः। एवञ्च चमत्कारः जन्यः, जनिका भवति भावना इति तयोः सम्बन्धः कः
इति सर्वं संकलय्य स तु विद्यार्थी ज्ञातुं शक्नोति। अन्यथा किं भवति? रसगंगाधरस्य विषये एव विद्यार्थिनां वैराग्यं भवति। किं भोः तर्कशास्त्रमेव अत्यन्तं जटिलमस्ति, इदं शास्त्रं कथं वा अस्माभिः पठनीयम् इति चिन्ता आगच्छति, चिन्ता आवृणोति विद्यार्थिनः। अतः आरम्भे अन्यशास्त्रसम्बद्धाः अत्र आनुकूल्यतां ये गच्छन्ति तादृशप्रमेयाः किञ्चिदिव आरम्भे अस्माभिः निरूपणीयाः भवन्ति। अतः तदपि उच्यते। अनन्तरं अस्माकम् इदानीम् अलङ्कारशास्त्रे तत्र विद्यार्थिनां प्रोत्साहनार्थम् एतत् सर्वं वक्तव्यं भवति। अन्यस्मिन् शास्त्रेषु एतत् सर्वं नास्ति, पश्यतु भवान् कथमस्ति रसास्वादः इति तत्र श्लोकानां कथनप्रसङ्गे विशेषरूपेण तत्र कथं रसः आविर्भवति, अस्माकं योऽयम् आनन्दः अत्र कथम् उपलभ्यते इति सम्यक् तेषां मनसि यथा भावना भवेत् तथा अस्माभिः निरूप्य अलङ्कारशास्त्रे तेषाम् अभिरुचिः वर्धनीया भवति अस्माकम्। अन्यशास्त्रेषु अविद्यमानाः केचन प्रमेयाः अस्माकम् अलङ्कारशास्त्रे एव शोभन्ते अतितराम्। बिम्बप्रतिबिम्बभावः इति वर्तते, वस्तुप्रतिवस्तुभावः इति वर्तते। कोऽयं बिम्बप्रतिबिम्बभावः? वेदान्तशास्त्रे बिम्बप्रतिबिम्बभावो नाम अन्यः। तत्र भगवान् भवति बिम्बः, जीवाः भवन्ति प्रतिबिम्बाः। तेषु मध्ये किञ्चिदिव सादृश्यं वर्तते। तदधीनत्वेति तत्सादृश्यं तत्र भवति। अत्र बिम्बप्रतिबिम्बो भावो नाम कः? वस्तुतः भिन्नयोरपि योर्द्वयोर्पदार्थयोः सादृश्यवशात् अभेदाद्यवसानं क्रियते, तर्हि तयोर्द्वयोर्पदार्थयोः बिम्बप्रतिबिम्बभावः इति नूतनसिद्धान्तः अत्र उल्लिखितो वर्तते। अतः अस्माकं शास्त्रे विशिष्टविषयाः सन्ति इति सम्यक् निरूपणीयम्। यद्यपि अत्र उदाहरणत्वेन ये श्लोकाः उदाह्रियन्ते तेषु श्लोकेषु अत्यन्तं स्वारस्यं भवति। यतः अहं जानामि एतेषां श्लोकानाम् उद्धरणं कृत्वा यदि उपन्यासं वयं कुर्मः, अन्यशास्त्रीयविद्यार्थिनः अस्मान् समागत्य पृच्छन्ति, भोः स तु श्लोकः अत्यन्तं समीचीनो वर्तते, अस्माकं शास्त्रे पुनः नीरसता वर्तते, अस्माभिरपि कथमपि कदाचित् यदि वेला भवति, समयो भवति, तर्हि अवश्यम् अस्माभिरपि अलङ्कारशास्त्रम् अध्येतव्यम् इति अन्ये विद्यार्थिनः अस्मान् पृच्छन्ति। अतः तादृशश्लोकानां कण्ठस्थीकरणेन अयं महान् उपयोगः वर्तते। यत्र सभा प्रचलति, सभायां विद्यार्थिनः सम्भाषणं कुर्वन्ति, उपन्यासं कुर्वन्ति, तत्र अलङ्कारशास्त्रीयः विद्यार्थिनः विशिष्यन्ते। विशेषतः सर्वानपि प्रमोदयन्ति एते विद्यार्थिनः। यतः वारं वारम् उदाहरणश्लोकानां कथनानन्तरं विशिष्टव्याख्यानानन्तरं भाषायाम् एतेषां विद्यार्थिनां किञ्चिदिव वैदुष्यं भवति, स्वाधीनता भवति। तदानीम् एते विद्यार्थिनः प्रस्फुरन्ति सभायाम्। अतः विद्यार्थिषु प्रोत्साहनाय ते श्लोकाः अवश्यं तैः कण्ठस्थीकरणीयाः। एवं भाषणार्थं तेषां प्रोत्साहोऽपि अत्यन्तम् आवश्यको भवति। विषयास्तु बहवः वर्तन्ते विषयाः। गुणः नाम कः? दोषः नाम कः? बाह्ये गुणः अन्यः, अस्माकं काव्यप्रपञ्चे गुणः अन्यः, दोषः अत्र अन्यः, तत्र अन्यः। एवञ्च
अत्र अलङ्कारशास्त्रे ये विषयाः निरूपिताः सन्ति ते विषयाः अन्यत्र विशिष्य अन्यशास्त्रेषु नैव उपलभ्यन्ते। अतः अन्यशास्त्रीयविद्यार्थिनः यथा प्रतिपादयन्ति स्वविषयं तथैव अस्माभिरपि तथा निरूपयितुं शक्यते। अपि च गहनविषयो अत्र नास्ति इति न वक्तुं शक्यते। सर्वे जानन्ति किम् अलङ्कारशास्त्रं वा, ओ एवं चेत् कामसम्बद्धम् एतत् शास्त्रम्। कामप्रचोदकाः श्लोकाः अत्रैव विपुलतया उपलभ्यन्ते। ते एवं जानन्ति, तथा नास्ति। रसगंगाधरं पश्यतु, ध्वन्यालोकम् अवलोकयन्तु, न केवलं विमर्शन्तु, सम्यक् समीचीनतया महिमभट्टस्य व्यक्तिविवेकग्रन्थं स्वीकृत्य एकदा परिशीलयन्तु। अत्यगाधविषयाः तत्र निरूपिताः सन्ति। लक्षणानामका शक्य संबंध लक्षण इति उक्तं जगन्नाथेन। लक्षणायाः कारणं किं? तात्पर्यानुपपत्तिर्वा अन्वयानुपपत्तिर्वा? तात्पर्यानुपपत्तिर्नाम का इति विशिष्य परिष्कारः कृतो वर्तते। शाब्दबोधविचारः तत्र वर्तते। अतः न केवलम् उपमायत्र सादृश्य लक्ष्मीरुल्लसति द्वयोः हंसीव कीर्तते कृतिः स्वर्गङ्गाम् अवगाहते इत्यादि श्लोकानां कथनानन्तरम् उदाहरणेषु लक्षणस्य समन्वयः क्रियते। एतावान् एव विषयः नास्ति। गहनविषयाः अत्र अन्तर्भूताः सन्ति इति विद्यार्थिनां प्रति बोधनीयाः। तदा तदा सभायाम् एते विषयाः तैः निरूपणीयाः। यथा तैर्निरूप्यन्ते तथा अस्माभिः किञ्चिदिव कार्यं करणीयं भवति। अतः महिमभट्टस्तु व्यक्तिविवेकग्रन्थे व्याकरणशास्त्रस्य विषये बहु उक्तवान् अस्ति। तर्कशास्त्रमधिकृत्यापि विमर्शनं कृतवान् अस्ति। एतत् सर्वं यदि ब्रूमः सभायां वयमेव अध्यापकाः तर्हि चकितनयनाः अस्मान्नेव पश्यन्ति सभासदः। अतः अलङ्कारशास्त्रम् अत्यन्तं समीचीनमस्ति। विद्यार्थिनाम् आकर्षणे यद्यपि अत्र अस्माकम् आनुकूल्यं वर्तते, तर्कशास्त्रे ये विषयाः प्रतिपाद्यन्ते क्लिष्टतराः, यद्यपि मनसि क्लेशं ते जनयन्ति, अर्थज्ञान अनन्तरं विलक्षण आनन्दः तत्रापि भवत्येव। परन्तु अत्र सुलभतया विषयाः ज्ञातुं शक्यन्ते अलङ्कारशास्त्रे। अतः विद्यार्थिनाम् इदम् आनुकूल्यम् अस्ति। किम् आनुकूल्यं वर्तते, कथं ते विषयाः ज्ञाताः भवन्ति इति अध्यापकाः सुलभया शैल्या सरलया वाण्या मुदरया गिरा सर्वं प्रतिपादनीयं भवति। अतः इदम् अलङ्कारशास्त्रम् अन्यत् यद्यत् शास्त्रं वर्तते तेभ्यः शास्त्रेभ्यः इदं शास्त्रम् अतीव विशिष्टमस्ति, अतीव प्रतिभाति, सर्वत्रापि शोभते। सर्वेष्वपि महाविद्यालयेषु इदं शास्त्रं वर्तते। अस्माकं संख्यादृष्ट्या बाहुल्यमपि वर्तते। अतः किं करणीयं, कार्यागारः इति आयोज्यते। अतः महाविद्यालयेषु सर्वत्रापि विश्वविद्यालयः महाविद्यालयान् उद्दिश्य आदेशं देयं भवति। आदेशः देयः किमिति, एकैकस्य कविं स्वीकृत्य अथवा एकैकस्य ग्रन्थं स्वीकृत्य तत्र विस्तृतरूपेण कार्यागारः भवेत्। तदानीं शास्त्रीयविद्यार्थिनां कृते प्रोत्साहः भवति। यद्यपि अस्माभिः किं क्रियते, साहित्यदर्पणः इदानीम् अस्माभिः विमृष्टः, यतः पाठ्यत्वेन अयं ग्रन्थः निक्षिप्तो वर्तते, अथवा रसगङ्गाधरः, ध्वन्यालोकः।
भामहस्य ग्रन्थः कः तत्र कोऽयं विचारः प्रवर्तते न ज्ञातमेव पूर्णरूपेण एवमेव किञ्चिदिव अवज्ञातं ज्ञातं वर्तते अतः सहस्राधिक एतावत्पर्यन्तम् एतत्कालपर्यन्तं प्राक्तनग्रन्थाः सहस्राधिकाः समुपलभ्यन्ते अलङ्कारशास्त्रे अतः प्रतिग्रन्थम् अधिकृत्य कुत्रापि कर्णाटकराज्ये कार्यागारः भवेत् तद्विषयक कृतिः काचित् रचनीया भवति परन्तु सा कृतिः प्रमाणदृष्ट्या दीर्घतरा कृतिः न भवेत् अल्पा भवेत् एवं चेत् पठन्ति सर्वे अन्यथा प्रक्षिपन्ति अतः तथा अस्माभिः यत्नः आचरणीयः तद्दिशि अध्यापकानां दायित्वं बहु वर्तते अतः इदानीम् अलङ्कारशास्त्रस्य पुनः अलङ्कारशास्त्रे इदानीं व्यञ्जनावृत्तिः इति वर्तते नूतना काचित् वृत्तिः एव अलङ्कारशास्त्रज्ञैः आविष्कृता वर्तते अन्येषु शास्त्रेषु व्यञ्जनावृत्तिर्नास्ति ध्वनिरित्यपि नास्ति एतत् सर्वम् एतत् शास्त्राधीनमस्ति अतः अस्मिन् शास्त्रे विषयाः न्यूनाः इति कदापि न भवति बहवः विषयाः सन्ति एवं अलङ्कारशास्त्र पाठनकाले अस्माभिः पारायणं करणीयम् अन्यशास्त्राणां किञ्चिदिव परिचयः देयः अपि च एकैकं विषयम् अधिकृत्य किञ्चिदिव विलिख्य विद्यार्थिनः प्रति अस्माभिरेव देयं भवति विद्यार्थिनाम् उद्दिश्य अस्माभिरुच्यते इमं विषयम् अधिकृत्य किञ्चिदिव विलिख्य आनयतु नैव सः आनयति नैव लिखति बालस्तावत् क्रीडासक्तः तद्वदेव अन्यान्यकार्येषु निमग्नाः भवन्ति विद्यार्थिनः अतः अध्यापकैरेव विशिष्य कश्चन प्रयत्नः अस्माभिरेव करणीयो भवति भोः तथा स्थितिरस्ति अस्माकम् अतः एकैकविषयमधिकृत्य सरलया भाषया किञ्चिदिव विवृत्य अस्माभिः देयम् एवं चेत् स तु विषयः परीक्षायाः अपि उपयोगी भवति स तु विषयः भाषणार्थमपि स तु विषयः उपयुक्तवान् भवति अतः ते किं कुर्वन्ति तं विषयं स्वीकृत्य कण्ठस्थीकरणं कुर्वन्ति तदपि अस्माकम् अनुकूल्यमेव अतः पाठनप्रसङ्गे पाठनक्रमे इदमपि अस्माभिः आयोजयितुं शक्यते बहु भवति यतः सर्वेष्वपि महाविद्यालयेषु अध्यापकाः अत्यधिकाः न भवन्ति न्यूनाः एव तेषां पाठनार्थमेव समयः न उपलभ्यते भवतु नाम अथापि किं करणीयं भवति स्थितिरेवमस्ति अतः कश्चन यत्नः अस्माभिः आचरणीयः एव इति अहं तु जानामि अपि च अभिवृद्धि उपायेषु मध्ये कार्यागाराणाम् आयोजनं विश्वविद्यालयेन क्रियते अपि च तत्र अध्यापकाः किं कुर्युः अन्यान्य पाठशालां प्रविश्य अथवा अन्यान्य महाविद्यालयं प्रविश्य एकं कविं स्वीकृत्य तस्य कवेः योऽयं विशिष्टविचारः वर्तते विलक्षणः प्रमुखः प्रधानः विचारः वर्तते स तु विचारः तत्र प्रतिपादनीयो भवति तथा यदि क्रियते अध्यापकस्य विशेषपाण्डित्यं भवति अपि च विद्यार्थिषु उत्साहः भवति नूतनविषयः ज्ञातो भवति तदर्थं
विश्वविद्यालयः अवकाशः प्रकल्पनीयः, अवकाशः देयः, तेषां साहाय्यं देयं भवति। इदानीं पुनः करोना समयः, किमपि कर्तुं न शक्यते। विद्यार्थिनः पाठं शृण्वन्ति इति वयं विभावयामः, किं कक्ष्यासु एव विशेष अवधानदृष्ट्या पाठं नैव शृण्वन्ति। एवं चेत् गृहे स्थित्वा ते विद्यार्थिनः कथं वा पाठं शृणुयुः। अथापि यदि एते विषयाः संक्षिप्य विलिख्य एतत् यदि वयं प्रयच्छामः तर्हि तं विषयं स्वीकृत्य परीक्षायाः अयं विषयः उपयुक्तो भवति इति दृष्ट्या वा तैः ते विषयाः कण्ठस्थीकृताः भवन्ति। तथापि अस्माभिरेव आचरणीयं भवति। स्थितिरेवमस्ति एतत्। अतः अलङ्कारशास्त्रम् अन्यशास्त्रेभ्यः न्यूनं कदापि न भवति। बहवः ग्रन्थाः, बहवः नूतनाः विषयाः अत्र उल्लसिताः सन्ति। सर्वत्र देशे कार्यागाराः, सेमिनार् इत्यादिकं सर्वं तत्र तत्र भवन्त्येव। अतः अन्यशास्त्रवत् एतस्यापि शास्त्रस्य अतीव महत्त्वं सर्वत्र दृश्यते। विद्यार्थिनः बहवः अस्माकं सौभाग्यवशात् उपलब्धाः सन्ति। तान् विद्यार्थिनः स्वीकृत्य यदि विशेषरूपेण पाठनं कुर्मः वयं, तेषु यदि शास्त्रे अस्मिन् उत्साहः यथा वर्धते तथा यदि वातावरणं यदि वयं परिकल्पयामः तर्हि इदं शास्त्रम् अत्यन्तं विस्तृतं भवति, अभिवृद्धं गच्छति, अवश्यम् अभिवृद्धिं गच्छत्येव। अतः एतावदुक्त्वा यदि प्रश्नाः भवन्ति प्रष्टुमर्हन्ति भवन्तः। यद्यपि अध्यापकाः पाठनविषये यद्यपि भवन्तः सर्वे निष्णाताः कुशलाः एव अहं जानामि, तथापि यावद् अनुभूतं मया तावदेव भवतां पुरतः स्थापितो वर्तते। बहवः अधिकारिणः तेभ्यः सर्वेभ्यः हार्दं नमस्कारं वितीर्य विरमति भाषणात् अयं जनः। हरये नमः। प्रश्नाः सन्ति चेत् हस्तम् उत्थापयन्तु। रवि जोशी वर्यः। रवि जोशी महाभागः अनुमति अस्ति वा? हा अस्तु, प्रष्टुं शक्नुवन्ति। हरि ओम्। कृपया पृच्छतु। श्रूयते? पृच्छन्तु। श्रूयते। नमो नमः आचार्य। रवि जोशी इति। अत्र कण्ठस्थीकरणं पद्धतिः प्राचीना पद्धतिः इति अस्ति, तथा आधुनिकरीत्या किञ्चित् लेखनाभ्यासः कारयामः चेत् वरम् इति मम अभिप्रायः। किमर्थम् इत्युक्त्वा अस्माभिः तत्र व्याल्युवेशन् कृते यदा आगच्छामः तत्र लेखनाभ्यासः अथवा लेखनाभावः दरीदृश्यते तत्र। अतः आधुनिकरीत्या प्राचीनकाले तत्र एषा व्यवस्था नासीत् तत्र। इदानीं सर्वव्यवस्था वर्तते तत्र। लेखनाभ्यासस्य आवश्यकता अस्ति। अत्र एकः विषयः। अन्यत्र उत्तमः विचारः भवद्भिः उक्तं तत् स्पेशल् लेक्चर्स् अर्थात् अन्य महाविद्यालयेषु के सन्ति अध्यापकाः, तैः अन्यत्र गत्वा अस्माकं महाविद्यालयं प्रति आमन्त्रणं दत्वा तत्र विशेष उपन्यासरीत्या तत् कर्तव्यं। तत् उत्तमः विचारः। एकैकं कविं वा शास्त्रकारं वा स्वीकृत्य यदि विशेषरूपेण उपन्यासः भवति, लेखनमपि यदि भवति तर्हि सर्वेषां समेषाम् उपयोगः भवति। सत्यं सत्यम्। परन्तु लेखनं विद्यार्थिभिः अवश्यं करणीयमेव। यदि कण्ठस्थीक्रियते तत् सुलभरूपेण कण्ठस्थीकरणं भवति। यतः प्रतिदिनं यदा कक्ष्यां प्रविशन्ति विद्यार्थिनः झटिति पाठात् आरम्भानन्तरम् अनुक्षणमेव तस्य पारायणक्रमः यदि भवति तर्हि
कण्ठस्थीकृता भवन्ति श्लोकाः अनन्तरं ते लेखितुमपि शक्नुवन्ति। यदि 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 किमपि न ज्ञायते किं लिखन्ति? अतः लेखनाभ्यासः अत्यन्तं वरः। तदर्थं विषयाणां ज्ञानं कण्ठस्थीकरणम् एतदपि तत्र साहाय्यं विधास्यन्ति। करणीयं सर्वं करणीयं। केजी महेश्वर्याः श्रीमद्भ्यः प्रणामाः। श्रीमन्तः वयं प्राक्शास्त्रीतः आचार्यपर्यन्तं यदि साहित्याध्ययनं कुर्मः शताधिकान् वा श्लोकान् कण्ठस्थीकुर्मः तत्तु सम्यक् मुखे तिष्ठति, यत्र कुत्रापि तत् वक्तुं शक्नुमः। तथापि शतश्लोकानां कण्ठस्थीकरणेन 7 वर्षाणाम् अध्ययनेन अपि बहवः अस्मासु श्लोकरचनायां तथा समर्थाः न भवन्ति। अत्र कारणं किम् इति जिज्ञासा। एवम् अत्र अवश्यं कारणं वदामि। यद्यपि मया योऽयं क्रमः उक्तः सोऽपि अत्र अस्माकम् अनुकूल्यतां सम्पादयति, अनुकूल्यतां विधास्यत्येव। यदा अस्माभिः बहूनां श्लोकानां कण्ठस्थीकरणं क्रियते तर्हि श्लोकानां कथनप्रसङ्गे योऽयं स्वरः वर्तते अथवा रागः इति यः वर्तते सः रागः स्वरः मनसि भवेत्। वारं वारं तदेव वक्तव्यम्। अतः इदानीं छन्दसां कथनकाले अस्माभिः किं करणीयम्? उक्ता वसन्ततिलकादपजा जगौगः इति रागेणैव तद्वक्तव्यम्। श्लोकानां कण्ठस्थीकरणकालेपि तथैव योऽयं रागः तत्र वर्तते प्रसिद्धतया तं रागम् अनुसृत्यैव श्लोकाः वारं वारं पठनीयः। एवं चेत् किं भवति अस्माकं मनसि पुनः छन्दशास्त्रम् अधीत्य तत्र इदानीम् अयं गणः वर्तते वा न वर्तते वा इति विचारः एव न भवति। यदा अस्माभिः इदानीं ननमययुतेयं मालिनी भोगिलोकैः इति वर्तते, वारं वारं वक्तव्यं। ननमययुतेयं मालिनी भोगिलोकैः अयमेव श्लोकः इति न, इदमेव वाक्यम् इति न। योऽयं श्लोकः अस्यां वृत्तौ विरचितो वर्तते स तु श्लोकः वक्तव्यः। इदमुपनतमेवं रूपमक्लिष्टकान्ति न च खलु परिभोक्तुं नैव शक्नोमि हातुं, न च खलु परिभोक्तुं नैव शक्नोमि हातुं, न च खलु परिभोक्तुं नैव शक्नोमि हातुम् इति यदा अस्माकं मनसि अयं रागः तिष्ठति तदानीं झटिति श्लोकान् रचयितुं वयं प्रभवामः। सुलभोऽयं मार्गः। अतः इदानीं ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं वारं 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 एतदेव वक्तव्यम्। एवं चेत् किं भवति? स तु रागः मनसि अवबद्धो भवति, दृढबद्धो भवति। एवं चेत् किं भवति? झटिति अस्माभिः तद्रागमनुसृत्यैव तत्र अन्यानि पदानि यदि वयं निक्षिपामः श्लोकाः रचिताः भवन्ति सुलभतया। धन्यवादः। अन्ये प्रश्नाः भवन्ति वा? रवि जोशी महाभागः पुनः प्रष्टुमिच्छति। पृच्छन्तु भो। हरि ओम्। आचार्य क्षम्यतां, तत्र शास्त्रस्य महत्त्वम् आरम्भिककाले आदौ प्रादेशिकभाषया वदामः चेत् कापि किमपि दोषं भवति? किमर्थमिति आरम्भकाले तत् महत्त्वम् उक्त्वा यदि आरम्भं कुर्मः चेत् किञ्चित् तेषाम् आनुकूल्यं भवति इति। यतः मया उक्तं
संस्कृतायां ये यैः साहित्यशास्त्रम् अधीतमस्ति ते एव संस्कृतं ज्ञातुं प्रभवन्ति। सत्यम्। अतः अस्माभिः कर्णाटकभाषा अपि तत्र तत्र प्रयुक्ता भवति। एवं सत्यम्। तत्र नो चेत् उद्देशः सफलं न भवति। उद्देशः अतः तेषु उत्साहः एव न वर्तते। अन्यत् सर्वं कथं वा ब्रूमः वयं। सत्यम्। एवं। धन्यवादः आचार्य। डॉक्टर शालिनी स्यात् इति मन्ये। हरि ओं महोदय। याज्ञवल्क्यशिक्षायां वर्तते शतेन गुणिता याति सहस्रेण च तिष्ठति शतानां च सहस्रेण प्रेत्यच्चेह च तिष्ठति। मन्ये यदि कंठस्थीकरणं न भवति केवलं लेखनेन एव कतिधा स छात्रः लिखिष्यति कतिधा लेखनेन च तस्य कंठस्थीकरणं भवति। इयं नवीना या पद्धतिर्वर्तते अथवा वदन्ति लॉर्ड मैकाले पद्धति मध्ये वैदिकी या परंपरा वर्तते किं सा परंपरा अथवा आचार्यवर्यैः सुरेशाचार्यवर्यैः यदुक्तं कंठस्थीकरणम् आवश्यकं भवति। आचार्य रमाकान्त शुक्ल महोदयाः अपि इदं प्रमाणयन्ति यत् कंठस्थीकरणम् आवश्यकं वर्तते। परञ्च एतत् सत्यं नास्ति। यतोहि लेखनेन कतिधा लेखनेन कियन्तश्छात्राः सन्ति ये लेखनेन सहस्रमन्त्रान् स्मरन्ति सन्ति वा? नैव। यदि आचार्यवर्य अहम् एते प्राश्निकाः ये पूर्वम् आसन् ते पूर्वपक्षं कृतवन्तः तान् प्रति वच्मि। तथा च आचार्यैः यदुक्तं तत् शोभनं वर्तते। वेदमन्त्राणां कंठस्थीकरणस्य याज्ञवल्क्यशिक्षायाम् इयं पद्धतिः कंठस्थीकरणानन्तरं किं भवति? यदा अस्माभिः विलिख्यते ते एव श्लोकाः तर्हि संस्कारः दृढो भवति। कदापि विस्मरणं न जायते। एवञ्च आरम्भे कंठस्थीकरणं करणीयम् अनन्तरं लेखनमपि करणीयम्। एकदा लेखनेनैव तत्र मनसः तत्र विशिष्यरूपेण मनसः तत्र सन्निधाय यदि लेखनं क्रियते तर्हि संस्कारः दृढो भवति। तर्कशास्त्रे एवं जैनमते कुत्रचित् एवं विचारितो वर्तते। तर्कशास्त्रेपि किमिति केचन विद्यार्थिनः अस्माकं प्रति आगत्य वदन्ति सर्वम् अहम् अधीतवान् विस्मृतिः जायते कुतः इति प्रश्नः क्रियते। एवं चेत् अस्माभिः तत्र अवलोकनं करणीयं भवति। स्मृतिः कदा जायते? यदि संस्कारः भवति तर्हि स्मृतिः जायते। संस्कारजन्यं ज्ञानं स्मृतिः इति। संस्कारः यदि दृढो भवति तर्ह्येव झटिति स्मरणं भवति। संस्कारदार्ढ्यार्थं किं करणीयम्? उपायाः के तत्र इति विचारितः शास्त्रेषु। दृढसंस्कारार्थं विषये यदि अस्माकम् अभिरुचिर्भवति तर्हि एकदा यदि श्रूयते तर्हि दृढसंस्कारः जायते एव इति वदन्ति। तत्र आसक्तिः अत्यन्तम् आवश्यकी इति वदन्ति। यतः इदानीं सिनेमा तत्र गीतं भवति एकदैव ते शृण्वन्ति झटिति तेषां मनसि तद् गानं गीतं वा तिष्ठति। कथं तिष्ठति? तत्र आसक्तिर्वर्तते। अतः योऽयं संस्कारः तत् श्रवणानन्तरम् अत्र जागर्ति स तु संस्कारः एकदैव दृढो भवति कदाचित्।
अन्यथा किं भवति संस्कारस्य दृढार्थं दार्ढ्यार्थम् अस्माभिः स एव विषयः वारं वारं चिन्तनीयो भवति। यदि रीकाल् क्रियते तर्हि अयं संस्कारः दृढो भवति इति शास्त्रेषु उच्यते। यदि संस्कारः दृढो भवति तर्हि झटिति स्मरणं जायते। अतः दृढसंस्कारार्थं बहवः उपायाः सन्ति। तेषु उपायेषु मध्ये लेखनमपि एकः उपायः। यदि यद्यत् अस्माभिरवगतम् अस्ति, इदानीं कश्चन श्लोकः मया कण्ठस्थीकृतः, परन्तु यदा सभां प्रति गच्छामि तदानीं विस्मरणम्। अतः किं करणीयं भवति, यद् वक्तव्यम् इति मम मनसि वर्तते स सर्वापि विचारः यदा एकदा मयैव पत्रे विलिख्यते तर्हि भाषणप्रसङ्गे सभायां तस्य विस्मृतिर्न भवति। कुतः? संस्कारः दृढः सञ्जातः। अतः दृढसंस्कारार्थं कण्ठस्थीकरणम्, अनन्तरं यद्यत् कण्ठस्थीकृतमस्ति तस्यैव लेखनं यदि क्रियते तर्हि द्विः बद्धं भवति, सुबद्धं भवति, तदानीं सर्वमपि अस्माकम् आगच्छति। धन्यवादः धन्यवादः धन्यवादः। धन्यवादः धन्यवादः। ये प्रश्नान् पृष्टवन्तः तांश्चापि धन्यवादाः। सुरेशाचार्यवर्यः अलङ्कारशास्त्रस्य शास्त्रत्वपुरस्सरं प्रदत्तं विषयं बहु मनोज्ञेन अनुभवभूयिष्ठेन सरलया भाषया प्रत्यपादि तान् सर्वेभ्यः पक्षतः कर्नाटकसंस्कृतविश्वविद्यालय पक्षतश्च धन्यवादान् वितरामि। नमस्ते। नमांसि भूयांसि सर्वेभ्यः।